धूपम् दशाङ्गम् च पटीरङ्गलागुग्गुलु संयुतम् धूपम् गृहाण देवेश विरूपाक्ष नमोऽस्तु ते श्रीसाम्बसदाशिवाय नमः धूपमाघ्रापयामि दीपम् इन्दर्कनलनेत्राय पुरत्रयपते नमः श्रितवर्तिसु संयुक्तम् दीपोऽयम् अवलोक्यता श्रीसाम्ब सदाशिवाय नमः दीपम् दर्शयामि नैवेद्यम् शुद्धान्नम् पायसा नानापाकादधीनि च षड्रसादीनि देवेश भुक्त्वा शम् मे सदा, सदा शिवाय नमः सर्वम् महानिवेद्यम् निवेदयामि नमस्ते शान्तमनसे सोमनाथाय शम्भवे ेलालभङ्गकर्पूर ताम्बूलम् प्रतिगृह्यता श्रीसाम्बसदाशिवाय नमः ताम्बूलम् समर्पयामि कर्पूरनीराजनम् चन्द्रादित्यौ च धरणिः विद्युनाग्निस्त्वमेव च त्वमेव सर्वज्योतिं श्रीभजनीराजनम् प्रभो श्रीसाम्बसदाशिवाय नमः कर्पूरनीराजनम् समर्पयामि यो वेदादौ स्वरः प्रोक्तो वेदान्ते तस्य प्रकृतिलीनस्य जः परः स्वमहेश्वरः श्रीसाम्ब सदाशिवाय नमः मन्त्रपुष्पम् समर्पयामि चन्द्रशेखरभूतेश त्रिलोचनवृषध्वज प्रदक्षिणम् करिष्यामि प्रकृष्टफलसिद्धये श्रीसाम्बसदाशिवाय नमः प्रदक्षिण समर्पयामि नमस्ते देव देवदेवेश सृष्टिस्थित्यन्धहेतवे सोमसूर्याग्निमेत्राय नमः सोमार्धमौलये श्रीसाम्बसदाशिवाय नमः नमस्कारान् समर्पयामि ऋणपादगदारिद्र्य दौर्भाग्यादिनिवर्तये अशेषाघविनाशाय प्रसीद मम शङ्कर दुःखशोकाग्निसन्तप्तम् संसारभयपीडितम् बहुपापकृतम् दीनम् पाहि माम् वृषवाहन नमः शिवाय साम्बाय कारणत्रयहेतवे निवेदयामि चात्मानम् त्वम् गदिः परमेश्वर श्रीसाम्ब सदाशिवाय नमः अनन्त नमस्कारान् समर्पयामि स्तोत्रम् जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराराध्य जय सर्वसुरार्चितः जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिरादाश्च जय विश्वम्बरो व्यय जय विश्वैकवन्द्येश जय नागेन्दुभूषण जय शम्भो जय नित्यनिरञ्जन जय नाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोद्धारणप्रभो प्रार्थना प्रसीद मे महादेव संसारादद्य नित्यतः सर्वपापक्षयम् कृत्वा रक्ष माम् परमेश्वर महादारिद्र्यदग्भव्य महापापहस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः गृहैः प्रपीड्यमानस्य मम शङ्कर अर्घ्यप्रदानम् कुबेरमित्रदेवेश भूते शत्रिपुरान्तक पार्वतीहृदयानन्द प्रथमार्घ्यम् गृहा न भोः शिवाय नमः इदमर्घ्यमिदमर्घ्यमिदमर्घ्यम् मर्ध्याम। उमाकान्तनमस्तुभ्यम् जडामकुटमण्डित चन्द्रमौळे चन्द्रमौळेरुनेत्रत्वम् गृहाणार्घ्यम् द्वितीयकम् सदा शिवाय नमः इदमर्घ्यमिदमर्घ्यमिदमर्घ्यम् कैलाशवासिम् देवेश भुवनत्रयपालक पञ्चब्रह्मस्वरूपत्वम् गृहाणार्घ्यम् तृतीयकम् श्रीसाम्बसदाशिवाय नमः इदमर्घ्यमिदमर्घ्यमिदमर्घ्यम् समुद्रमथनोद्भूत चण्डहालाहलाशन तुरीयार्घ्यम् गृहाणेतत् मया दत्तम् दयानिधे श्रीसाम्बसदाशिवाय नमः इदमर्घ्यमिदमर्घ्यमिदमर्घ्यम् अम्बिकायै नमस्तुभ्यम् नमस्ते देवि पार्वती गृहाणार्घ्यम् मया दत्तम् सर्वसिद्धिप्रदा भव श्री अम्बिकायै नमः इदमघ्यमिदमर्घ्यमिदमर्घ्यम् सुब्रह्मण्यमहाभाग कार्तिकेयसुरेश्वर इदमघ्यम् प्रदास्यामि सुप्रीतो भव सर्वदा श्रीसुब्रह्मण्याय नमः इदमघ्यमिदमघ्यमिदमघ्यम् नन्दिकेशमहाभाग शिवध्यानपरायन इदमर्घ्यम् प्रदास्यामि सुप्रीतो भव सर्वदा श्रीनन्दिकेश्वराय नमः इदमघ्यमिदमघ्यमिदमर्घ्यम् नीयकण्ठपदाम्भोज परिस्फुरितमानस शम्भो सेवा देहि चण्डेश्वर नमोऽस्तु ते श्रीचण्डिकेश्वराय नमः दमर्घ्यमिदमर्घ्यमिदमर्घ्यम् अनेन अर्घ्यप्रदानेन श्रीसाम्बसदाशिवः प्रीयता श्रीसाम्बसदाशिवाय नमः यथास्थानम् प्रतिष्ठापयामि शोभनार्ते क्षेमाय पुनरागमनाय च शिव अष्टोत्तरनामशतकस्तोत्रम् जय शम्भो विभो रुद्र स्वयम्भो जय शङ्कर जयेश्वर जयेशान जय सर्वज्ञकामद नीलकण्ठ जय श्रीद श्रीकण्ठ जय अष्टमूर्ते अष्टमूर्तेऽनन्तमूर्ते महामूर्ते जयानग जयपापहरानङ्ग निस्सङ्गाभङ्गनाशन जय त्वम् त्रिदशाधार त्रिलोकेश त्रिलोचन जय त्वम् त्रिपथाधार त्रिवार्गत्रिभिरूर्जित त्रिपुरारे त्रिधामूर्ते जयैकत्रिजटात्मक शशिशेखरशूलेश पशुपालशिवाप्रिय शिवाप्रिय शिवात्मक शिव श्रीद सुहृत् श्रीसदनोजय भूतेश गिरीश त्वम् गिरीश्वर जयोऽग्ररूपभीमेश भवभर्ग जय प्रभो जयदक्षाध्वरध्वंसिन् अन्धकध्वंसकारक रुण्डमालिम् कपालिम् त्वम् भुजङ्गाजिलभूषण दिगम्बर दिशाम् नाथ व्योमकेशचिताम् पते जयाधार निराधार भस्माधारधराधर धार, देवदेव महादेव देवदेशादिदैवत वह्निवीर्य जयायो निजसम्भव भव शर्वमहाकाल भस्माङ्गसर्पभूषण त्र्यम्बकस्थपदेवाचाम् पते भो जगताम् पते शिविष्ठविरूपाक्ष जयलिङ्गवृषध्वज नीलोहितपिङ्गाक्ष जयखड्वाङ्गमण्डन कृत्तिपासमभिर्बुध्य मृडानीश जडाम्बुभृत् जगद्भ्रातर्जगन्मातः जगत्तात जगद्गुरो पञ्चवक्त्र महावक्त्र कालवक्त्रगजास्य भृत् दश महाबाहो महावीर्य महा महाबल अघोरघोरवक्त्रत्वम् सद्यो जात उमापते सदानन्दमहानन्द नन्दमूर्ते जयेश्वर एवम् अष्टोत्तरशतम् नाम्नाम् देवकृतम् तु ये शम्भोर्भक्त्या स्मरन्तीह शृण्वन्ति च पठन्ति च न तापास्त्रिविधास्तेषाम् न शोको न रुजादयः ग्रहगोचरपीडा च तेषाम् क्वापि न विद्यते प्रज्ञारोग्यमायुष्यम् सौभाग्यम् भाग्यमुन्नतिम् विद्याधर्मे मतिश्यम्भोः भक्तिस्तेषाम् न संशयः सत्यम् ब्रवीमि परलोकहितम् ब्रवीमि सारम् ब्रवीम्युपनिषद् हृदयम् ब्रवीमि संसारमुल्पनमसारमवाप्यजन्तोः सारोऽयमीश्वर पदाम्बुरुहस्य सेवा ये वै प्रदोष परमेश्वरस्य कुर्वन्त्यनन्यमनसोङ्घ्रिसरोज पूजा नित्यम् प्रवृद्ध धन सौभाग्य संबद्धिकास्थलोक नम शिवा गो नमः शिवाय